ओम प्रणमामि। पठामः पठामः वा? भवतु मङ्गलम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धनन्दाकौमुदीयं विरच्यते। गतपाठे अस्माभिः पुंवत्कर्मधारय जातीयदेशीयेषु इति सूत्रस्थः विचारः कृतः। ततः परम् ओटायुवतिस्तोककतिपयदृष्टिधेनु इत्यादि सूत्रस्य उदाहरणानि अपि दृष्टानि। ततश्च प्रशंसावचनैश्च इति सूत्रं पठितम्। ततः परम् तदेव प्रशंसावचनैश्च इत्यत्रैव कश्चन विशेषः अपि ज्ञातः यत् तत्र मतल्लिका, काण्डम्, उद्धः, मचर्चिका, तल्लजः इत्यादयः शब्दाः तत्र नियतलिङ्गाः सन्ति इति कृत्वा तत्र विशेष्य पदं स्त्रीलिङ्गे वा पुल्लिङ्गे वा भवति तर्हि अपि प्रकृते तत्पुरुषे एतेषु नियतलिङ्गेषु परिवर्तनं न भवति, अपि च समस्तपदस्य तदेव लिङ्गं भवति यत् एतेषां लिङ्गं भवति। ततः परं युवा खलति पलितबलिनजरतीभिः इति सूत्रं पठितम्। तस्मिन् सूत्रे च तत्र लिङ्गविशिष्टपरिभाषया प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषया तत्र केवलस्य यूनः एव खलत्यादिभिः समासः इति न, परन्तु स्त्रियां विद्यमाना वर्तते या युवतिः, नाम स्त्रीलिङ्गे युवति, युवति इति शब्दस्यापि तत्र समासः भवति इति विचारः कृतः। अधुना वयम् अग्रिमं सूत्रं पठिष्यामः। सूत्रम् अस्ति कृत्यतुल्याख्या अजात्या इति। तत्र कृत्यतुल्याख्याः इति प्रथमं पदं, प्रथमाविभक्तेः बहुवचनान्तम्, अजात्या इति तृतीयाविभक्तेः एकवचनं भवति। कथं तत्र समासः विग्रहः वक्तव्यः इति चेत् तुल्यम् आचक्षते इति तुल्याख्याः। उपपद समासः भवति, उपपद तत्पुरुषसमासः भवति अत्र कुत्र तुल्याख्याः इति। ततश्च कृत्याश्च तुल्याश्च कृत्यतुल्याख्याः इत्येवम् इतरेतरयोगद्वन्द्वः भवति। प्रथमाविभक्तिः वर्तते, प्रथमाविभक्तेः बहुवचनान्तं वर्तते। न जातिः अजातिः तया अजात्या एवम्। तत्र कथयति ग्रन्थकारः, नाम व्याख्याग्रन्थकारः सूत्रार्थं कथयति। सूत्रार्थः मूलेन कृतः, परन्तु तेन उच्यमानः वर्तते। किम्? कृत्यप्रत्ययान्ताः तुल्यवाचकाश्च जातिभिन्नवाचकेन समानाधिकरणेन समस्यन्ते सः तत्पुरुषः इत्यर्थः। तत्र समानाधिकरणेन तत्पुरुषः, विभाषा, सुपु, सह सुपा, समासः इत्यादयः अनुवृत्तयः अधिकाराः च अनुवर्तन्ते। एवं खलु
कृत्यप्रत्ययाः च के भवन्ति इत्यपि अस्माभिः बहुधा पूर्वं चर्चितं वर्तते। कृत्यानां कर्तरि वा इत्यत्र वा अथवा अन्यत्र वा कृत्यानां प्रसंगे। तर्हि ते प्रत्ययाः अत्रापि स्मर्तव्याः। वयं जानीमः धातोः इति सूत्रस्य अधिकारे तिङ्भिन्नाः सन्ति ये प्रत्ययाः तेषां कृतसंज्ञा भवति कृदतिङ्। तत्रापि प्राङ्नुलः णुल् त्रिचौ इत्यतः पूर्वं कृदतिङ् इत्यतः आरभ्य णुल् त्रिचौ इत्यतः पूर्वं ये तव्यत् अनियर् अण्यत् यत् इत्यादयः प्रत्ययाः पठिताः कतिपये तेषां तत्र कृत्य इति संज्ञा भवति। ते प्रत्ययाः नाम ते तत्प्रत्ययान्ताः सन्ति ये शब्दाः ते तुल्यवाचकाश्च तुल्यार्थवाचकाः च ये वर्तन्ते शब्दाः ते जातिभिन्नवाचकेन समानाधिकरणेन समस्यन्ते इति। समानाधिकरणत्वं स्यात्, समानाधिकरण्यं स्यात् उभयोः मध्ये। पूर्वं तु एतावता तु अस्माभिः जात्या नाम तत्र ओटा युवति स्तोक कतिपय दृष्टिधेनु वशा वेहद्वष्पेणि प्रवृत्तश्रोत्रयाध्यापकधूर्तेर्जातिः इति। तत्र जातिवाचकः पोटादिभिः सह समस्यते। प्रकृते कृत्यतुल्याख्याः शब्दाः अजातिवाचकेन शब्देन सह समस्यते। अतः उभयो भेदः स्पष्टः ज्ञातव्यः। तत्र पूर्वपदं जातिवाचकं भवति स्म। प्रकृते जातिभिन्नवाचकं पदम् उत्तरपदं भवति। जातिवाचकं नास्ति अत्रापि, परन्तु भेदस्पष्टतायै वदन्नस्मि एतं विषये। अतः एवं सूत्रार्थः भवति। तत्र उदाह्रियते अधुना किम् भोज्योष्णम् इति। तस्य कथं विग्रहः? भोज्यं च तदुष्णं च इति विग्रहः क्रियते। अत्र पश्यतु, पूर्वपदं यदस्ति भोज्यम् तस्य कृत्यान्तत्वं वर्तते। कृत्यान्तत्वस्य अजातिवाचकेन सह समासस्य इदम् उदाहरणं वर्तते। कथं कृत्यान्तत्वम् इति चेत् तत्र कृत्यप्रकरणे वयं पठिष्यामः ऋहलोर्ण्यत् इति। तेन ण्यत् इति प्रत्ययः विधीयते, तस्य या इति अवशिष्यते। भुज धातोः विधीयते, भुजपालनाभ्यवहारयोः इति सूत्रेण इति धातोः। अतः भुज ण्यत्, ण्यतः या अवशिष्यते। धातोः गुणः भवति भोज या, भोज्य सु अं पूर्वरूपं भोज्यम् इति। अर्हे कृत्य प्रत्ययः, प्रकृते यः प्रत्ययः अस्ति सः अर्हार्थे वर्तते। तत्सर्वमपि कृदन्तेषु स्फुटीभविष्यति। कथयति अग्रे, भोज्य उष्ण शब्दयोः क्रियागुणशब्दत्वात्। भोज्य शब्दः क्रियापरकः, उष्ण शब्दः गुणशब्दः नाम गुणवाचकः। विशेषणत्वे नाम उभयोः अपि विशेषणत्वं, क्रियाशब्दानामपि विशेषणत्वं भवति, गुणशब्दानामपि विशेषणत्वं भवति। अतः विशेषणत्वे कामचारात् अनियतपूर्वनिपाते प्राप्ते नियमार्थम् इदम्। तर्हि विशेषणद्वयमपि यदि लब्धम् तर्हि विशेषणं विशेष्येण बहुलम् इत्यनेन यदि समासः अत्र वक्तव्यः तर्हि तु पदद्वयमपि अत्र विशेषणम् एव वर्तते। विशेषणं पदद्वयस्यापि विशेषणत्वात् तत्र कस्य पूर्वनिपातः स्यात् अथवा पूर्वनिपाते कामचारः स्यात्, नाम यस्य कस्यापि पूर्वनिपातः शक्येत
परन्तु यस्य कस्य तु अत्र पूर्वनिपातः नापेक्षितः इति कृत्वा नियमार्थम् इदं नियमार्थम् उच्यते। किं? कृत्यतुल्याख्या अजात्या। अतः कृत्यप्रत्ययान्तस्य एव अत्र पूर्वनिपातः भवति भोज्य इत्यस्य। कुतः? प्रथमान्तनिर्दिष्टत्वात्। प्रथमान्तं च किं? कृत्यतुल्याख्या इति। एवं खलु। इदानीं तुल्याख्यानां नाम तुल्याख्याः सन्ति ये शब्दाः, अथ तुल्याख्यस्य शब्दस्य अजातिवाचकेन सह उदाहरणं प्रस्तूयते। तदस्ति तुल्यश्वेतः इति। तस्य विग्रहः तुल्यश्चासौ श्वेतश्च इति। एवं रीत्या विग्रहः क्रियते। उभयोः गुणवचनतया तुल्यशब्दोऽपि गुणवाचकः, श्वेतशब्दोऽपि गुणवाचकः। विशेषणत्व अनियमेऽपि गुणश्च नाम कः इति अस्माभिः गोतो गुणवचनात् इत्यत्र व्याख्यायां पठितम् आसीत्। तत्र लक्षणम् अस्ति, तदपि मध्ये मध्ये द्रष्टव्यं, स्फुटं भवति स्त्रीलिङ्ग प्रकरणे। अस्तु, उभयोः गुणवचनतया विशेषणत्व अनियमेऽपि तुल्यशब्दस्यैव पूर्वनिपातः। विशेषणत्व अनियम नाम उभयोः गुणवचनत्वं वर्तते। अतः कृत्वा तत्र तुल्यशब्दस्य एव पूर्वनिपातः स्यात्। किं कथयति अत्र? विशेषणत्व अनियमेऽपि नाम विशेषणत्वस्य अनियमः अत्र वर्तते। एवं खलु। नाम कः शब्दः कस्य प्रकृते विशेषणत्वं स्यात्, अथवा इदं शब्दद्वयमपि कस्यचित् अन्यस्य एव विशेषणरूपः रूपं भवति। एषः अश्वः तुल्यः वर्तते, श्वेतश्च वर्तते, तर्हि तस्य अश्वस्य एव इदं विशेषणद्वयं सम्पद्यते। तथा चेत् तदेव पूर्ववदेव समस्या, कस्य पूर्वनिपातः स्यात् इति चेत् तुल्याख्यः यः शब्दः वर्तते तस्य एव पूर्वनिपातः प्रकृते भवति। अतः तुल्यश्वेतः इति रूपं साध्यते। स्पष्टः एतावान् विषयः इति मन्ये। अग्रे कथयति आख्याग्रहणस्य प्रयोजनमाह। कुतः तुल्याख्या इति कथयति? तुल्यार्थवाचकाः सन्ति ये शब्दाः, तेषां सर्वेषामपि अत्र ग्रहणं भवति। एतदर्थम् आख्याग्रहणं कृतं सूत्रे। अतः सदृशादयः अन्येऽपि शब्दाः अत्र गृहीताः भवन्ति। तत्र उदाह्रियते सदृशश्वेतः इति। सदृशशब्दस्य तुल्यपर्यायत्वात् इति भावः। सदृशशब्दः प्रकृते तुल्यपर्यायः वर्तते। अतः सदृशश्वेतः इति रूपं सिद्ध्यति। एवं खलु। इदानीं प्रत्युदाहरणविचारः क्रियते। किमुच्यते? अजात्या किम् इति। अजात्या इति किमर्थमुच्यते? कृत्यतुल्याख्या इत्येव उच्येत। एतावदेव यदि उच्येत तर्हि तु जातिभिन्नेन सह अपि समासः स्यात्। क्षन्तव्यः, जातिवाचकेन सह अपि समासः स्यात्, यस्तु नेष्टः। यथा भोज्यः ओदनः इति अत्र प्रत्युदाह्रियते। कथयति अत्र ओदनशब्दस्य जातिवाचित्वात् तेन अयं समासो न भवति इत्यर्थः। ओदनशब्दः जातिवाचकः वर्तते, अतः अयं समासः न भवति। ओदनः जातिवाचकत्वं भजते। एवं खलु। अपि च जातिलक्षणमपि मध्ये मध्ये स्मर्तव्यं। क्व?
जातेरस्त्री विषयादयोपधात् इत्यत्र खलु। तत्र सकृदाख्यात आकृतिग्रहणजातिः लिङ्गानाञ्चन सर्वभाक् सकृदाख्यातनिर्ग्राह्या गोत्रं च चरणैः सह इति त्रिविधं जातिलक्षणमुक्तं वर्तते। तार्किकजातिलक्षणविवेचनपूर्वकम्। अतः सोऽपि स्पष्टः भवति विषयः। अतः तद् सः विषयः अस्माभिः पठितः इति कृत्वा अत्र तद् विवरणे न गच्छामि। अत्र ओदनशब्दः जातिवाचकः अस्ति इति कृत्वा ओदन इत्यनेन भोज्य इति कृत्यान्तस्य समासो न भवति इत्यर्थः। एवं किल। अग्रे कथयति ननु एतत् समासाभावेऽपि अयं समासः यदि न स्यात् तथापि विशेषणसमासः दुर्वारः। विशेषणसमासः तु अत्र भवितुम् अर्हत्येव। क्व भोज्य ओदनः इत्यत्र विशेषणं किं भोज्यः इति पदम्, विशेष्यं किम् ओदनः इति पदम्। नाम अस्तु कृत्यतुल्याख्या अजात्या इत्यनेन निषेधः खलु उच्यते न वा? अत्र अजात्या इति निषेधः कृतः वर्तते। अपि च एतेन समासः अपि उच्यते, परन्तु समासे कश्चन निषेधः कृतः वर्तते। नाम अजातिवाचकेन शब्देन सह एव समासः भवति, जातिवाचकेन शब्देन सह तु समासः न भवति। तर्हि अस्तु, तर्हि तत्र उच्यते नाम एतत् समासः भावेऽपि, नाम अयं समासः यदि न क्रियते तथापि विशेषणसमासस्तु भवत्येव खलु। अजात्या इति निषेधः क्रियते खलु। क्व भोज्य ओदनः। अतः नाम अजातिवाचकः नाम जातिवाचकः अस्ति ओदन इति शब्दः प्रकृते। अतः समासः न भवति इति अजात्या इति निषेधेन अत्र समासः न प्रवर्तते, अस्य समासस्य अभावः जायते। अस्तु, परन्तु अन्यः तु प्रकारान्तरेण तु समासः भवितुम् अर्हति एव खलु। कः समासः? विशेषणसमासः। केन? विशेषणं विशेष्येण बहुलम् इत्यनेन न वा? अजात्या इति प्रतिषेधः प्रवृत्तः चेत् किम्? वयं विशेषणं विशेष्येण बहुलम् इत्यनेन अत्र समासं पश्यन्तः स्मः। तथा चेत् प्रकृते भोज्यौदनः इति समासः भविष्यति। परन्तु सः अपि नेष्टः, प्रकृते समासः एव नेष्टः, परन्तु सः समासः दुर्वारः, नाम वारयितुं न शक्यते, नाम तस्य प्रवृत्तिः अस्ति एव इति। एवं खलु। अजात्या इति निषेधः उक्तः अस्तु, परन्तु अपरः समासः तु जायमानः अस्ति एव खलु। अतः तस्य विधानम् अत्र भवितुम् अर्हति। सत्यं भवता सम्यक् शङ्कितं, परन्तु तथा न। अत्र अस्ति काचित् युक्तिः। का युक्तिः इत्यत आह किमाह मूले द्रष्टव्यम्। प्रतिषेधसामर्थ्यात् विशेषणसमासोऽपि न इति। नाम प्रतिषेधः कृतः खलु अजात्या इति, नाम जातिवाचकेन न इति। तत्सामर्थ्यात् विशेषणसमासोऽपि न भवति। तत्कथयति अग्रे व्याख्याता। पश्यतु। भोज्यशब्दपूर्वनिपातस्य उभयत्र अपि विशिष्टतया उभयत्र अपि अविशिष्टतया अजात्या इति पर्युदासवैयर्थ्यादिति भावः। नाम भोज्यशब्दपूर्वनिपातस्य, नाम तेन समासः क्रियेत वा एतेन वा समासः स्यात् वा, नाम अजात्या इति पदाभावे प्रकृते समासः स्यात् वा अथवा एतेन वा समासः स्यात्। नाम भोज्यशब्दस्य पूर्वनिपातस्तु उभयथापि भविष्यति।
भोज्य शब्द पूर्वनिपातस्य उभयत्रापि अविशिष्टतया नाम उभयत्रापि तत्र विशेषः नास्ति। तथा चेत् अजात्य इति प्रतिषेधः एव कुतः? यदि अत्र समासः एव कर्तव्यः क्व भोज्यश्चासौ ओदनश्च इत्यत्र, तर्हि अजात्या इति पदस्य वैयर्थ्यं खलु स्यात्। किं तस्य प्रयोजनम्? यतः एतेन अत्र यदि यदि एतन्निषेधात् परमपि नाम अजात्या इति निषेधात् परमपि तत्र विशेषणसमासप्रवृत्तिः यदि स्यात् तर्हि अजात्याति निषेधः व्यर्थः एव खलु पक्षे। तर्हि भोज्यौदनः इति प्रयोगः सेत्स्यति एव, परन्तु प्रयोजनं नास्ति खलु। अतः प्रकृते अजात्य तत्र सिद्धान्तः अजात्याति निषेधसामर्थ्यबलादेव तत्र विशेषणसमासः अपि न प्रवर्तते, तस्यापि प्रवृत्तिः न भवति। अन्यथा अजात्याति निषेधः एव व्यर्थः स्यात्। अयं च निषेधः व्यर्थः सन् एतं सिद्धान्तं ज्ञापयति यत् प्रकृते विशेषणसमासः अपि न भवति इति। अतः भोज्यः ओदनः एतावदेव भवति, एवं खलु। एवञ्च एतावान् विचारः अत्र अस्ति। अत्र विषयः कश्चन नावगतश्चेत् शक्यः प्रष्टुम्। स्पष्टम्? अग्रे गच्छामः। अग्रे सूत्रम् अस्ति वर्णो वर्णेन इति। तत्र वर्णः इति प्रथमान्तं पदम्, वर्णेन इति तृतीया विभक्त्यन्तं पदम्। समानाधिकरणेन तत्पुरुषः विभाषा सुप्सुपा सहसुपा सुप्स सहसुपा समासः इत्यादि अनुवर्तते। किं कथयति ग्रन्थकारः व्याख्याता च इति पश्यामः। कथयति शेषपूरणेन सूत्रं व्याचष्टे, नाम सूत्रे सूत्रस्य अर्थावगमनाय यावान् भागः अपेक्षितः तावन्तमेव भागम् उक्त्वा तावन्तमेव अवशिष्टं भागम् उक्त्वा सूत्रं व्याख्याति, सूत्रं व्याचष्टे, व्याचष्टे अर्थात् व्याख्याति। किं समानाधिकरणेन इति, किं कः सूत्रार्थः कृतः? समानाधिकरणेन सह प्राग्वत् इति, नाम वर्णवाचिना समानाधिकरणेन वर्णवाची समस्यते सः तत्पुरुषः भवति इत्यर्थः। नाम अत्र पूर्वपदमपि वर्णवाचकं भवति, उत्तरपदमपि वर्णवाचकम् एव भवति। अतः तादृशवर्णवाचकेन वर्णवाची यः भवति शब्दः तस्य समासः भवति इत्यर्थः। सः तत्पुरुषः भवति। उदाह्रियते किं? कृष्णसारङ्गः इति। कृष्णशब्दः कृष्णावयवके लाक्षणिकः इति। प्रकृते कृष्णशब्दः, कृष्ण अर्थात् ब्लैक, काला इति हिन्द्यां, ब्लैक इति आङ्ग्ले। कृष्णशब्दः कृष्णावयवके लाक्षण, नाम कृष्णावयवकः, नाम कृष्णः अवयवः, कृष्णाः सन्ति अवयवाः यस्य सः कृष्णावयवकः। कश्चन अपि सर्पो वा अन्यो वा यः कोऽपि पदार्थः तस्मिन् लाक्षणिकः नाम लक्षणया स्वीक्रियते इत्यर्थः। कश्चन यः वर्तते सर्पादिः सः कृष्णः अस्ति इत्यर्थः, यद्यपि कृष्णस्तु वर्णः इति। सामानाधिकरण्यम्, अतः प्रकृति सामानाधिकरण्यं भवति इति अर्थः। कथं विग्रहः?
कृष्णश्चासौ सारङ्गश्च इति विग्रहः। एवं खलु? सारङ्गशब्दः नाम यस्मिन् बहवः वर्णाः भवन्ति। हिन्द्यां वदन्ति चितकबरा, एवं किल? बहुनां वार्तिकमपि आगतं सारङ्गः। भवतः शब्दः सम्यक् न श्रूयते। एकं वार्तिकम् आसीत् सारङ्गः पशुपक्षिणोः, तत्र पक्ष्यर्थोऽपि भवति, चातकपक्षी इत्यपि अर्थः भवति। चातकः हरिणः इत्यपि भवति, भृङ्गः, मातङ्गदः इति बहवः अर्थाः सन्ति। प्रकृते वर्णवाचकः इति। पठामः अग्रे। विशेषणसमासेन सिद्धे इदं प्रपञ्चार्थम्। विशेषणसमासेनैव सिद्धिः भवति स्म, तथापि प्रपञ्चार्थं नाम स्पष्टतार्थम् इति वक्तव्यं, तावदेव। यद्यपि केचन अत्र अस्य औचित्यं प्रतिपादयन्ति, परन्तु तदौचित्यं शेखरकारेण नागेशेन न स्वीक्रियते। तस्यैव अनुसरणं च कुर्वता एतेन अपि अत्र प्रतिपादितम् अस्ति। किञ्चित् तद् श्रोष्यामः। एवमेव अन्यानि अपि उदाहरणानि अत्र ज्ञातुं शक्यन्ते। व्याख्यागतं विचारं पश्चात् चिन्तयामः। आदौ अत्र अन्यानि उदाहरणानि, यथा लोहितसारङ्गः, कृष्णशबलः, लोहितशबलः इत्यादीनि उदाहरणानि अपि अत्र भवितुम् अर्हन्ति। अथवा तत्र वर्णवाचकं पदं स्वीकृत्य अन्येन वर्णवाचकेन सह वयं तत्र योजितुं शक्नुमः, समासं तत्र कर्तुं शक्नुमः इत्यर्थः। एवं किल? ततश्च कथयति। किमुक्तं पूर्वं? नाम प्रपञ्चार्थम् इदं वर्तते इति, नाम स्पष्टतार्थम् इदं वर्तते। अन्य नाम विशेषणसमासस्य क्षेत्र विस्तारार्थम् अथवा क्षेत्र स्पष्टतार्थम् इदं वर्तते इति इत्येव स्वीकृतं वर्तते एतैः विद्वद्भिः। केचन तत्र कथयन्ति, किं कथयन्ति तदुच्यते। यत्तु वर्णो वर्णेष्वनेते इति स्वरविधौ प्रतिपदोक्तत्वात् अस्यैव ग्रहणार्थम् इदम् वर्णो वर्णेष्वनेते इति तत्रापि इदम् उदाहरीते। किं? कृष्णसारङ्गः इति तत्र स्वरविधिः नाम स्वरविधिविधायकम् इदं सूत्रं भवति। किं? वर्णो वर्णेष्वनेते। तत्सूत्रं यद्यपि अग्रे पठिष्यते, तस्य अर्थः वर्णवाचिनि उत्तरपदे एतवर्जिते, नाम एत इति शब्दवर्जिते वर्णवाची पूर्वपदं प्रकृत्या भवति, नाम प्रकृतिस्वरः तस्य भवति इत्यर्थः। कृष्णसारङ्गः इत्येव तत्र उदाह्रियते। तर्हि तत्र किमुच्यते? स्वरविधौ प्रतिपदोक्तस्य एव ग्रहणार्थम् इदं, नाम लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम्, नाम प्रतिपदोक्तस्यैव तत्र वर्णवाचकस्य शब्दस्य ग्रहणार्थम् एतत् सूत्रस्य प्रयोजनम् अस्ति इति केचन वदन्ति। परन्तु यत्तु ते वदन्ति तन्नास्ति इति पश्चात् वक्ष्यते। तेन सारङ्गस्य अवयवः कृष्णः, सारङ्ग अनुवर्तयामः। तेन सारङ्गस्य अवयवः कृष्णः, सारङ्गकृष्णः इत्यत्र वर्णो वर्णेष्वनेते इति स्वरः न इति केचन प्रयोजनं कथयन्ति अत्र।
एतस्य प्रयोजनस्य पूर्णतया स्पष्टता वर्णो वर्णेष्वनेते इति सूत्रस्य अवगमनात् परं भवितुम् अर्हति। अतः प्रकृते एवं केचन जनाः कथयन्ति, तच्चिन्त्यम्, तत्तु चिन्तनीयम् इति कथयन्ति। कर्मधारय समास प्रकरणे, कुतः चिन्त्यं तत्र कारणम् इति कथयति। कर्मधारय समास प्रकरणे वर्णो वर्णेष्वनेते इति सूत्रस्य पाठेन एव सिद्धेः इति दिक्। एवं खलु तत्सूत्रं कर्मधारय समास प्रकरणे पठ्यते, एवं खलु। परन्तु अत्र किं स्वारस्यम् एतदर्थं किञ्चित् उदग्रन्थाः अपि द्रष्टव्याः। यतः शेखरस्थः एषः विचारः इति मे भाति। शेखरम् एकवारं पश्यन्नस्मि अहम्। वर्णो वर्णेष्वनेते, लाखलति कृत्य किमुक्तम्, सारङ्गः चित्रः, तदेव। न च वर्णो वर्णेष्वनेते इति स्वरविधायके प्रतिपदोक्तस्य अस्यैव ग्रहणार्थम् इदम्। अतएव सारङ्गावयवः कृष्णः सारङ्गकृष्णः इत्यत्र तेन पूर्वपदप्रकृतिस्वरः न भवति। केन? लक्षणप्रतिपदोक्तेन वर्णो वर्णेष्वनेते इत्यनेन कर्मधारय स्वरप्रकरणे तत्पाठेन सिद्धेः इति दिक्। नाम तत्पाठेन, नाम कस्य वर्णो वर्णेष्वनेते इति सूत्रस्य पाठेनैव सिद्धेः। परन्तु कर्मधारय स्वर प्रकरणे, सत्यं सत्यं, न तु कर्मधारय प्रकरणे, कर्मधारय स्वर प्रकरणे, नाम कर्मधारय स्वर विधायका, नाम कर्मधारय सम्बद्धाः ये स्वराः सन्ति तत्सम्बद्धं यत् प्रकरणं वर्तते, क्व षष्ठाध्याये इति तस्मिन् प्रकरणे वर्णो वर्णेष्वनेते इति सूत्रस्य पाठेन एव सिद्धेः, नाम तत्र वर्णो वर्णेष्वनेते इति सूत्रस्य पाठसामर्थ्यादेव तत्र कृष्णसारङ्गः इत्यत्र पूर्वपदप्रकृतिस्वरः सिद्ध्यति, अपि च सारङ्गकृष्णः इत्यत्र पूर्वपदप्रकृतिस्वरः न सिद्ध्यति। कुतः? यतः सारङ्गकृष्णः इत्यत्र तु सारङ्गावयवः कृष्णः एवं रीत्या विगृह्यते, तत्र कर्मधारयः नास्ति। अतः कर्मधारयस्तु कुत्र वर्तते? कृष्णश्चासौ सारङ्गश्च इत्यत्र। अतः कर्मधारये एव तत्र पूर्वपदप्रकृतिस्वरत्वं भविष्यति, कर्मधारयेतरस्थले तु पूर्वपदप्रकृतिस्वरत्वं न भविष्यति। अतः तत्प्रतिषेधार्थं प्रतिपदोक्तस्यैव तत्र वर्णवाचकस्य ग्रहणार्थम् इदं सूत्रम् अपेक्षितं। किम्? वर्णो वर्णेन इति यदुच्यते कैश्चित् तन्नास्ति इत्यर्थः, तन्न भवति इत्यर्थः। यतः तत्र वर्णो वर्णेष्वनेते इति विधानस्य कर्मधारे स्वरप्रकरणे पाठसामर्थ्यादेव सारङ्गकृष्णः इत्यत्र पूर्वपद स्वरनिवृत्तिः भवति इति कश्चन शेखरस्य विचारः यथावत् तत्र लिखितः अस्ति। चिन्ता नास्ति, अग्रे स्वरप्रकरणं पठित्वा कदाचित् इतोपि भवताम् इदं स्पष्टं भवितुम् अर्हति। तथापि व्याख्यात्रा उक्तम् इति चेत् इति कृत्वा किञ्चित् अस्माभिरपि दृष्टम्। अतः आहत्य नागेशेन किमुच्यते? नाम इदं सूत्रं प्रपञ्चार्थमेव अस्ति भोः, नाम विशेषणसमासस्य प्रपञ्चरूपमेव इदम्, अस्य विशिष्य अन्यत् किमपि प्रयोजनं नास्ति, स्पष्टतार्थं तावदेव। यद्यपि विशेषणसमासेनैव सिद्ध्यति इदम् इत्यर्थः। एवं खलु? तर्हि मन्ये अत्रापि स्पष्टता स्यात् भवतः। किमपि प्रष्टव्यं यदि वक्तुं शक्यते। हरिः ओम्। स्पष्टम् एव। अग्रे गच्छामः।
सूत्रम् अस्ति। इदानीं द्वितीयं पादं प्रविशन् अस्ति। कः ग्रन्थकारः एतावता प्रथमे एव पादे अस्ति। तत्र वर्णोवर्णेन एतावत्पर्यन्तं व्याख्यातम्। अन्तिमे सूत्रे गतवान् इदानीं। तत्र द्वितीयपादस्य अन्तिमसूत्रं प्रति गमिष्यति। प्रथमपादस्य तु कानिचन सूत्राणि अवशिष्टानि सन्ति, यथा कुमारश्रवणादिभिः चतुष्पादो गर्भिण्य मयूरव्यंसकादयश्च इति क्रमेण अग्रे तानि सूत्राणि वदिष्यति। परन्तु सद्यः अन्यत्र प्रविष्टवान् अस्ति। कुत्र? द्वितीयाध्यायस्य अन्तिमं सूत्रम् अस्ति। किं? द्वितीयाध्यायस्य द्वितीयपादस्य कडाराः कर्मधारये। कडाराः कर्मधारये, कडाराः कर्मधारये इति। कडाराः प्रथमाविभक्तेः एकवचनं, कर्मधारये इति सप्तमीविभक्तेः एकवचनं। तत्रत्य सूत्रक्रमः भवतः बुद्धौ स्यात् कदाचित्। तत्र पूर्वनिपातप्रकरणं प्रचलति इति चिन्तयामि। कुतः? पश्यतु, उपसर्जनं एवं तत्र सूत्रक्रमः। उपसर्जनं पूर्वं राजदन्तादिषु परं द्वन्द्वेघि अजाद्यदन्तम् अल्पाच्तरं सप्तमी विशेषणे बहुव्रीहौ निष्ठा वाहिताज्ञादिषु कडाराः कर्मधारये। एतैः सूत्र उपसर्जनं पूर्वम् इत्यतः आरभ्य एतावत्पर्यन्तं समासेषु केन पदेन कुत्र भाव्यं, पूर्वं वा परं वा इति निर्णयः क्रियते। तन्निर्णयसन्दर्भे एव कडाराः कर्मधारये इत्यपि अस्ति सूत्रम्। अतः एव कथयति किम्? उपसर्जनं पूर्वं व्याख्याता कथयति। उपसर्जनं पूर्वम् इत्यतः पूर्वम् इत्यनुवर्तते। पूर्वम् इत्यस्य अनुवर्तनं भवति। कडाराः इति बहुवचननिर्देशात् तदादिग्रहणम्। कडाराः इति बहुवचनं गृहीतम्, बहुवचननिर्देशात् तदादिग्रहणम्। तदादिविधिः यथा भवति। कडारादयः इति कडारादयः तदादिग्रहणं नाम, अतएव कडारादयः इति अर्थः कृतः खलु। कडारादयः शब्दाः नाम कडाराः नाम बहवः शब्दाः सन्ति, सः एकः एव शब्दः नास्ति इति। कडार इति इत्येव शब्दः नास्ति। तर्हि अत्र कडारस्य अर्थं गृहीत्वा बहवः कडाराः विवक्षिताः इति न। कुतः? स्वं रूपं शब्दस्य शब्दसंज्ञा। नाम वयं शब्दस्य अर्थेन समासं न कुर्मः, शब्दस्य स्वकीयेन रूपेण समासं कुर्मः। कडारः नाम पिङ्गलवर्णः, त्रिवर्णयुक्तश्च इति अमरः। इति अस्ति। अस्तु, एवं तर्हि बहुवचनेन प्रकृते कडारादयः गृह्यन्ते इत्यर्थः। नाम कश्चन गणः वर्तते, तत्र केचन शब्दाः, तत्र कडारशब्दः आदौ वर्तते इत्यर्थः। अतः सूत्रार्थः क्रियते किम्? कडारादयः शब्दाः कर्मधारये वा पूर्वं प्रयोज्याः। नाम विकल्पेन एते शब्दाः कर्मधारयापन्नाः भवन्ति तर्हि विकल्पेन एतेषां पूर्वनिपातः भवति। नाम एकस्मिन् पक्षे कडारादीनां पूर्वनिपातः भवति, अपरस्मिन् पक्षे यैः एते समस्यन्ते तेषां वा पूर्वनिपातः भवति। कडारश्चासौ जैमिनिश्च इति विग्रहः। जैमिनिः कडारवर्णीयः, वर्णवाचकः अयं शब्दः इति। पिङ्गलवर्णः पीला, पीला इति हिन्द्यां वदामः, येलो इति आङ्ग्ले वदामः। कडारश्चासौ जैमिनिश्च इति। जैमिनी इत्यत्र प्रकृते ऋषिविशेषः एव गृहीतः खलु। अत्र न ज्योतिषे कडारः इति भवद्भिः उक्तं पिङ्गलशब्दः। पिङ्गलवाचकः राशिः तुलाराशिः अपि भवति। तुलाराशिः अपि भवति वा?
आम् तथा च जैमिनिसूत्रमपि अस्ति जैमिनेः ज्योतिषे। तत्तु अस्तु भवतु। परन्तु मुनिविशेषः एव खलु जैमिनिः। जैमिनिः सः अतः सः एव नाम वेदव्यासस्य शिष्यः आसीत् जैमिनिः, ओम् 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 उत्तरमीमांसा कर्ता। आमाम् अस्तु, तर्हि सः पिङ्गलः आसीत् इति। अस्तु, तस्य वर्णः पिङ्गलः भवितुम् अर्हति। इतिहासः अत्र द्रष्टव्यः भवतु। तर्हि तत्र रूपद्वयमपि सम्भवति। किम्? कडार जैमिनिः। कडार इत्यस्य विकल्पेन पूर्वनिपातः, अपरस्मिन् पक्षे जैमिनि इत्यस्यापि पूर्वनिपातः, जैमिनि कडारः इति। एवं खलु? ओम् एतावान् विशेषः अस्मिन् सूत्रे वर्तते। स्पष्टः किल? आमाम् विकल्पः यदा प्रवृत्तिर्न भवति भवतः शब्दः स्पष्टः क्रियताम्। कडारः कर्मधारये एवं शब्दः श्रूयते, यतः इदानीम् उभयपक्षस्यापि रिकार्डिङ्ग् भवति। कडाराः कर्मधारये। तर्हि अस्य यदि विकल्पपक्षं त्यजामः एकवारं तर्हि कडार जैमिनिः इति भविष्यति। परन्तु विकल्पपक्षः किमर्थं त्यक्तव्यः? प्रयोगः तु अस्माभिः कथम् अपि कर्तुं शक्यते। कडार जैमिनिः, जैमिनि कडारः। अपि च कडारादयः इत्युक्तं खलु। तर्हि कडारादयः अन्ये के इत्यपि जिज्ञासा भवति वा न वा? मम जायमाना अस्ति। अतः एकवारं किम् अत्र गणपाठः गृहीतः वा इति पश्यामः। अष्टाध्याय्यां तावत् द्वितीयाध्यायस्य द्वितीयपादस्य, एवं खलु? द्वितीयपादस्य अन्तिमं सूत्रम् अस्ति भोः। कडारादिगण एव अस्ति। अत्र तु एकमेव उदाहरणं खलु दत्तम्। अतः गणपाठदर्शनं कुर्मः एकवारं। पश्यतु, कडार, गडुल, खञ्ज, खोड, काण, कुण्ठ, खलति, गौर, वृद्ध, भिक्षुक, पिंग, पिंगुल, पिंगल, तड, तनु, जठर, बधिर, मठर, कुब्ज, कुंज, बर्बर एते कडारादयः वर्तन्ते। अतः तान् अपि शब्दान् स्वीकृत्य वयम् एवं रीत्या, यथा कश्चन कुण्ठः वर्तते अथवा काणः अस्ति, अतः काणश्चासौ शकुनिश्च, काणशकुनिः, शकुनिकाणः उभयथा अपि प्रयोक्तुं शक्नुमः। खलति युवा, युवखलतिः एवं भवेत् वा? तथा चेत् युवा खलति फलित इत्यस्य का गतिः? एवं खलु। अधुना पूर्वं पठितं खलु, युवा खलति फलितवर्येण जरतीभिः, तत्र साधितं किं? युवखलतिः। तत्र युव इत्यस्य एव पूर्वनिपातः भवति खलु। तर्हि अत्र किं कर्तव्यं नाम, परत्वात् अस्य प्रवृत्त्या कामचारः आयाति। नाम खलति अपि पूर्वं भवितुमर्हति, परन्तु विशेषविधिसामर्थ्यात् कामचारः न भविष्यति। सत्यम्। युवशब्दस्वीकारे युवशब्दस्य एव पूर्वनिपातः, अन्यथा तद् किं प्रयोजनं, वैयर्थ्यं स्यात्। एवञ्च प्रकृते युव भिन्नः यः अन्यः शब्दः स्वीक्रियते तत्र कामचारः, तत्र विकल्पः। यथा वृद्धश्चासौ खलतिश्च, तत्र वक्तुं शक्यते वृद्धखलतिः, खलति वृद्धः। एवं रीत्या समन्वयनं कर्तव्यम्। एवं खलु। व्याख्यानतो विशेषप्रतिपत्तिः न हि सन्देहादलक्षणम् इति प्रथमा एव परिभाषा। व्याख्यानं कर्तव्यं, चिन्तनं कर्तव्यं। तत्र एतदलक्षणम् अस्ति, सम्यक् नास्ति इति न वक्तव्यम्। आम्, यत्तु इति शास्त्रविषये, यत्र तु यस्य तु शास्त्रत्वमेव नास्ति, दुष्टत्वं यत्र वर्तते, पाखण्डः यत्र वर्तते, तत्तु तिरस्कर्तव्यमेव, त्याज्यमेव च।
अस्तु भवतु। तर्हि मन्ये एतावान् विषयः स्पष्टः भवतः। आम् अग्रे गच्छामः। आम् सूत्रमस्ति कुमारश्रमणादिभिः कुमारश्रमणादिभिः इति। कुमारः इति प्रथमाविभक्तेः एकवचनम् अस्ति। श्रमणादिभिः इति तृतीयाविभक्तेः बहुवचनम् अस्ति। श्रमणा आदिः येषान्ते श्रमणादयः अयमपि कश्चन गणः। एवं खलु? आमाम् तत्र अस्यापि गणपाठस्य एकवारं दर्शनं भवतु। तत्र प्रथमस्य अन्तिमे भवति खलु। श्रमणा, प्रव्रजिता, कुलटा, गर्भिणी, तापसी, दासी, बंधकी, अध्यापक, अभिरूपक, पंडिता, पटु, मृदु, कुशल, चपल, निपुण एते श्रमणादयः सन्ति खलु। अस्तु, तर्हि कः सूत्रार्थः? पुंवत्कर्मधारयति पुंवत्वं न ततः पूर्वं व्याख्यात्रा किम् आरब्धम्? कुमारशब्दः श्रमणादिभिः समानाधिकरणैः समस्यते। एवं खलु? सः तत्पुरुषः इति अर्थः। कुमारी श्रमणा, कुमारश्रमणा इति। कुमारी चासौ श्रमणा च कुमारश्रमणा इति। पुंवत्कर्मधारय जातीयदेशीयेषु इत्यनेन सूत्रेण पुंवद्भावः भवति। कुमारी इत्यत्र कुमार इति आगच्छति। एवं खलु? तत्रुच्यते श्रमणा इत्यस्य अर्थः कः? श्रमणा परित्यक्त सर्वसंगा, यया सर्वेषामपि संगः त्यक्तः, सा श्रमणा भवति इति। एवं खलु? तेनैव श्रमः भवितुमर्हति। किं किं किं? यथा परित्यागः कृतः तस्मादेव तेनैव श्रमणः। न श्रमणा नाम या सर्वेषां संगं त्यक्तवती तावदेव। ऊर्जव्यवहारे अपि यथा यः संगं त्यजति वा सः श्रमणः। सः श्रमणः श्रवणं कर्तुमर्हति। श्रवणं न भो, श्रमणम्। आमां श्रमणं कर्तुमर्हति। श्रमणं नाम तद् स्त्रीलिङ्गस्थः अयं शब्दः वर्तते। पुल्लिङ्गे अपि भवति इति द्रष्टव्यं स्यादेव। अस्ति श्रमणः श्रमविशेषः एव। किमिति? बौद्धसन्न्यासिनः अपि नाम भवति। एतदादाय एव बौद्धाः कथयन्ति, पश्यन्तु पाणिनिः बौद्धः आसीत्, सः वैदिकः नासीत् इति। एकं सूत्रमपि एतादृशानि सूत्राणि दृष्टानि, परन्तु तत्तु तेषां भ्रमः। अस्तु, बौद्धाः अपि वैदिकाः एव खलु आसन्, पश्चात् ते पृथक् जाताः। अपि च बौद्धः नाम कः? यः बुद्धः प्रबुद्धः भवति, यस्य अन्तःकरणे वेदज्ञानस्य प्रकाशः जातः भवति। पश्चात् वैदिकानां केषाञ्चित् पाखण्डकारणात् बुद्धेन पृथक् संप्रदायः आरब्धः। यदा सः दृष्टवान्, अरे ये तो पशुओं को काट काट करके होम कर रहे हैं, अतः यदि एष एव वैदिक सिद्धान्तः इति उच्येत तर्हि त्यज्यते मया वेदः। अतः सः पृथक् सम्प्रदायमेव आरब्धवान्। नास्तिकदर्शनम् अतः एव उच्यते। एवमेव निरीश्वरवादी सः। भवतु, प्रकृतम् आगच्छामः। उदाहरणं स्पष्टमिति चिन्तयामि। अग्रे उच्यते, ननु गणे ननु सूत्रे कुमारशब्दस्य पुल्लिङ्गस्य एव पाठात्, पुल्लिङ्गः उक्तः कः? कुमारः इति उक्तः। कथमिह स्त्रीलिङ्गस्य उदाहरणम्? गणपाठे तु
श्रमणा इति स्त्रीलिङ्गे पठितम्। स्त्रीलिङ्गशब्दः पठितः, न तु पुल्लिङ्गः पठितः। तर्हि अस्य पुल्लिङ्गस्य स्त्रीलिङ्गस्थेन शब्देन सह समासः कथम्? समानाधिकरण्यं न भवेत् किल। कुमारश्चासौ कुमारी चासौ श्रमणा इति खलु उच्यते। परन्तु कथं सोऽपि विग्रहः तर्हि कृतः? यतः कुमारी श्रमणादिभिः इति तु नोक्तम्, कुमारश्रमणादिभिः इति खलु उक्तम्। अतः कुमार इत्यस्य एव समासः स्यात्। नाम कुमार इति पुल्लिङ्गस्य पुल्लिङ्गस्थेन एव समासः स्यात्। परन्तु येन समासः कर्तव्यः श्रमणादिगणे तत्र प्रथमः शब्दः स्त्रीलिङ्गे दृश्यते। तत्र यद्यपि लिङ्गान्तरे अपि शब्दाः वर्तन्ते, अध्यापक, अभिरूपक, पण्डित इत्यादि मूलप्रातिपदिकरूपाः शब्दाः अपि पठिताः वर्तन्ते, परन्तु तत्र स्त्रीलिङ्गस्थः अपि शब्दः प्रथमतया तावत् तत्र षट् सप्त शब्दाः तु स्त्रीलिङ्गस्थाः एव पठिताः। श्रमणा, प्रव्रजिता, कुलटा, गर्भिणी, तापसी, दासी, बन्धकी इत्यादयः। ततः परं स्त्रीलिङ्गभिन्नाः शब्दाः पठिताः। तर्हि कथं समासः अत्र? एषः पूर्वपक्षः, अवगतः वा? इत्यतः इहेति नाम अत्र मूले द्रष्टव्यम्। इह गणे श्रमणा, प्रव्रजिता, गर्भिणी इत्यादयः स्त्रीलिङ्गाः पठ्यन्ते। ननु गणे स्त्रीलिङ्गानाम् एव पाठे सूत्रस्य कथन्तेषु प्रवृत्तिः? एतत् किञ्चित् चिन्तनीयम्। गणे स्त्रीलिङ्गानाम् एव पाठे, गणे स्त्रीलिङ्गानाम् एव पाठः कृतः इति नास्ति खलु। पश्यतु, अग्रे अध्यापक इत्यपि प्रातिपदिकं दृश्यते गणे, अभिरूपक, पण्डित इत्यपि दृश्यते। आम्, ततः स्त्रीत्वविवक्षायां स्त्रीप्रत्ययः क्रियते, तर्हि अध्यापिका, अभिरूपिका, पण्डिता इत्यादयः सेत्स्यन्ति। अतः स्त्रीलिङ्गानाम् एव पाठः इति यद् एतेन उक्तं तत्तु चिन्तनीयं। केन? व्याख्यात्रा यदुक्तम्। अस्तु, भवतु। सद्यः सः न विषयः। सद्यः तु अस्माकं विषयः अस्ति कुमारशब्दः पुल्लिङ्गे पठितः, तस्य श्रमणा इति स्त्रीलिङ्गस्थेन सह समासः कथं स्यात् इति। एवं खलु? अग्रे उच्यते न च लिङ्गविशिष्टपरिभाषया इति वाच्यम्। नाम प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम्। इदानीं श्रमणा इति नाम कुमारः इति तत्र कुमारशब्दः पुल्लिङ्गस्थे, कुमार इत्युक्ते कुमारप्रातिपदिकं पुल्लिङ्गस्थम्। अतः तद्ग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम्। तस्य लिङ्गान्तरे विद्यमानः शब्दः यः सोऽपि अत्र गृहीतः भविष्यति। अतः कुमारी इति शब्दोऽपि गृहीतुं शक्यते। एवं खलु? तथा न वक्तव्यम्। कुतः न वक्तव्यम्? तत्सद्भावे प्रमाणाभावात्, नाम तस्याः परिभाषायाः प्रमाण, नाम प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं भवति इत्यत्र किं प्रमाणम्? यद्यपि एतावता अस्माभिः परिभाषा पठिता, परन्तु सा परिभाषा कुतः उत्पन्ना? तस्याः परिभाषायाः उत्पत्तौ किं बीजम्? अतः प्रातिपदिकग्रहणे इत्यनेनैव प्रकृते कुमारशब्देन कुमारी इति स्त्रीलिङ्गस्यापि ग्रहणं भविष्यति इत्यत्र प्रमाणं किम् इति चेत् आह कथयति किं प्रमाणं शृणु। लिङ्गेति एतदेवेति मूले द्रष्टव्यम्। लिङ्गविशिष्टपरिभाषायाः एतदेव ज्ञापकं बोध्यम्। इदमेव ज्ञापकम् अस्ति भोः, इदमेव प्रमाणम् अस्ति भोः इत्यर्थः। एतदेव खलु। इदानीं पाणिनिः एकत्र कुमारः इति पुल्लिङ्गे पठति, पुनः तस्य गणपाठे येन सह समासः कर्तव्यः तत् स्त्रीलिङ्गे पठति। गणपाठोऽपि आचार्येणैव रचितः, प्रकृते सूत्रम् अपि आचार्येणैव रचितम्। तथा चेत् कुमारः कथं श्रमणा स्यात्? श्रमणा च शब्दः नियतलिङ्गः नास्ति, स्त्रीलिङ्गे एव भवति इति नास्ति।
आम् आम् यथा प्रशंसावचनैश्च इत्यत्र मचर्चिका मतल्लिका इत्यादि व्यवस्था तु अस्य विषये नास्ति। एवं चेत् तर्हि तत्र उच्यते, नाम आचार्येण अत्र कुमारः इति पुल्लिङ्गे पठितः, येन सह समासः कर्तव्यः ते शब्दाः स्त्रीलिङ्गे पठिताः केचन। एतेनैव ज्ञायते यत् प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम्। अतः प्रकृतकुमारः इत्यत्र पुल्लिङ्गस्थं कुमार इति प्रातिपदिकं यदस्ति तस्य ग्रहणे सति स्त्रीलिङ्गस्थस्यापि कुमारी इत्यस्य ग्रहणं भविष्यति इत्यर्थः। एवं खलु। स्पष्टम्। अतः स्त्रीलिङ्गे विग्रह कुमारी चासौ श्रवण, तदनन्तरं पुंवदभावः भवति पुंवत्कर्मधारे इत्यनेन, तदनन्तरं कुमार श्रवण इति लभ्यते इत्यर्थः। एवं खलु। एतदपि इत्यर्थः। एतदेव तत्र एतस्य एतदपि इति अर्थः ज्ञातव्यः। कुतः? युवा खलति इति सूत्रे जरति ग्रहणस्यापि तज्ज्ञापकात् खलु। युवा खलति पलितवलिन जरतिभिः इत्यत्रापि सैव स्थितिः अस्ति खलु। युवा खलतिः अस्तु सङ्गच्छते। कुतः? युवा इति पुल्लिङ्गे, खलति इत्यपि पुल्लिङ्गे। तत्र युवा खलति पलित, युवा पलितः सङ्गच्छते, युवा वलिनः सङ्गच्छते, परन्तु युवा जरति इति कथं भोः? तत्र जरति इति स्त्रीलिङ्गे पठितः अन्तिमः शब्दः, येन सह समासः भविष्यति। युवा इति तु पुल्लिङ्गे, कथं समासः इति चेत् तदपि ज्ञापकं भवति। किं? प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम्। अतः तस्याः परिभाषायाः ज्ञापने इदं सूत्रद्वयं ज्ञापकं भवति। तदेव कथयति अग्रे। न हि युवन् शब्दस्य जरति सामानाधिकरण्यम् अस्ति। युवन् शब्दस्य जरति सामानाधिकरण्यं नास्ति, यद्यपि पूर्वं प्रतिपादितं कथञ्चित्। तत्र उक्तं खलु किम्? युवत्यामेव जरति धर्मोपलम्भेन तद्रूपारोपात् सामानाधिकरण्यम् इति उक्तम्। सः तु कश्चन प्रयासविशेषः, वस्तुतः सामानाधिकरण्यं नास्ति, परन्तु तत्र युवा इति शब्दस्य पाठस्य, जरति इति शब्दपाठस्य प्रयोजनं नाम किम्? इदमेव प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम्। अतः उद्ग्रन्थे यदि कदाचित् सा परिभाषा पठ्येत तत्र सहायकाः एते विचाराः भविष्यन्ति। प्रातिपदिकग्रहण नाम एतत् सूत्रद्वयं तस्याः परिभाषायाः बीजरूपं भवति इति एतदर्थम्। एतावान् विशेषः एतस्मिन् सूत्रे वर्तते। काचित् जिज्ञासा? स्पष्टं, समीचीनं। तर्हि वयम् अग्रे गच्छामः। अस्तु, अग्रे श्वः गम्यते। अद्य एतावदेव भवतु। अद्य अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तौक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। भवतु शुभदिनं। नमो नमः।